गुरुतरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम ओम नारायण नारायण नारायण। अधुना कथमः भाष्यभागः 12 अभूत् 12 अभूत्। अतः अनधिकृतानां 13 भाष्यभागः पठनीयः। पूर्वपक्षिणा उक्तं यत्तु अनधिकृतानां पारिव्राज्यम् इति। अनधिकृतानां कस्मिन् अनधिकृतानां कर्मणि अनधिकृतानां। कर्मणि अनधिकृतस्य कारणं किम्? अंधपङ्गवादयो वा नपुंसको वा इत्यादि कारणानि। यस्य कर्मणि अथवा अविवाहितः अव्यूढः नैष्टिक न तु नैष्टिकब्रह्मचारी नैष्टिकब्रह्मचर्यदीक्षां गृहीत्वा गुरुकुले वसन् गुरुं सेवते स तु शास्त्रोक्तनैष्टिकब्रह्मचारी। कश्चन गृहे वसति विवाहः नाभूत् दीक्षितनैष्टिकब्रह्मचारी नास्ति। यद्यपि गृहस्थो भवितुम् इच्छति विवाहः नाभूत्, किं वक्तव्यं तस्य? अतएव अनधिकृतः ಅಂದರೆ गृहस्थस्य अनधिकृतः। भेदं पश्य। नैष्टिक ब्रह्मचारी अभूत् किन्तु गार्हस्थ्ये अनधिकृतः विवाहस्य अभावात् तादृशस्य सन्यासः इति वदति। यथा भीष्मः गृहे अवसत्, न तु सन्यासी न वानप्रस्थः, किन्तु किं वक्तव्यं तस्य? भीष्मम् अधिकृत्य कुमारिलभट्टेन स्वकीयवार्तिके अपि विस्तरेण विचारितम्। अनाश्रमे न तिष्ठेत इति नियमो अस्ति। यं कमपि आश्रमं गृह्णीयात्, कुतः इति ब्रह्मचर्ये समाप्ते सति गृहस्थो वा सन्यासी वा भवेत् अथवा नैष्टिकब्रह्मचर्यं वा स्वीकुर्यात्। कुतः इत्युक्ते आश्रमे गृहीते सति आश्रमनियमाः तत्र अनुवर्तन्ते। आश्रमनियमानां पालनं कर्तुं शक्यते। नो चेत् ब्रह्मचर्यः समाप्तः, गृहस्थः नारब्धः, ಅಂತರಾಲೆ ಮೈಕ್ ಇಟ್ಟುಕೊಂಡು ಹೇಳುವುದು ಏನು ಅಭ್ಯಾಸವು? ಅಂತರಾಲೆ ಅವಸ್ಥೆಯೋರಂತರಾಲೆ ಪೂರ್ವಾಶ್ರಮಃ ಸಮಾಪ್ತಃ ಉತ್ತರಾಶ್ರಮಃ ನಾರಬ್ಧಃ ಆಶ್ರಮಾಣಾಂ ಅಂತರಾಲೆ ಯೋ ವಸತಿ ತಸ್ಯ ಕಸ್ಯ ಆಶ್ರಮस्य ನಿಯಮः ಭವೇತ್? न कस्यचित्। तेन नियमाभावात् आचाराभावात् भ्रष्टो भवति। अतएव यं कश्चन आश्रमं गृहीत्वा तस्य नियमं पालयेत्। नियमार्थम् एतत्तु नियमार्थं कश्चन कर्मार्थम् उच्यते। कर्माभावे नियमाभावे किं भवति? यथेष्टाचारो भवति। अतएव कश्चन नियमं गृह्णीयात् इति पूर्वकाले आसीत्। अतएव कश्चन श्लोको अस्ति, किं तत्? अनाश्रमे न तिष्ठेत दिनमेकमपि द्विजः इति श्लोकः। अनाश्रमे न तिष्ठेत दिनमेकमपि, एकमपि दिनम् आश्रमरहितो न भवेत्। आश्रम इत्युक्ते आश्रमनिमित्त नियमरहितः। यदा ब्रह्मचर्यं समाप्नोति तदा गृहस्थो वा सन्यासी वा न भवति। कं नियमं पालयेत् सः? नियमाभावो भवति। नैष्टिकब्रह्मचर्य दीक्षां गृहीत्वा नैष्टिकनियमान् पालयति चेत् पालयतु नाम। तथा चेत् किं भवति? नैष्टिकब्रह्मचर्यनियमान् पालयति चेत् सा ततः सन्यासी भवितुं शक्नोति। पुनः गार्हस्थ्यस्वीकारे नास्ति अधिकारः। यदि नैष्टिकब्रह्मचर्यं स्वीकरोति पुनः गार्हस्थ्यस्वीकारे अधिकारः नास्ति। तर्हि उपकुर्वाणब्रह्मचर्यानन्तरं गृहस्थो भवेत्। तर्हि एकस्मिन् यदि न लभ्यते चेत्, विवाहः न क्रियते, भार्या न लभ्यते, किं कुर्यात्? तत्र शास्त्रे नास्ति। किं कुर्यादिति शास्त्रे नास्ति। यदि नैष्टिकब्रह्मचर्यनियमान् पालयति चेत् नैष्टिकब्रह्मचारी भवति, तदा गृहस्थो भवितुं न शक्नोति, तत्र नियमो नास्ति। तर्हि उपकुर्वाण कथं तिष्ठेत्? कियन्तं कालं तिष्ठेत्? उपकुर्वाणः अभूत्, तत्र स्नानमुच्यते। किं स्नानं तत्?
स्नातकः तत् किमपि स्नानमुच्यते, तत् स्नाने कृते सति ब्रह्मचर्यं समाप्तम् इति। अथवा पूर्वकाले एवम् आसीत् इति मन्ये, कल्पनां करोमि। सः यद्यपि अध्ययनं समाप्तं, यावत् भार्या न लभ्यते अथ विवाहः न भवति तावत् विवाहपर्यन्तं गुरुकुलवास इव गुरुकुले स्थित्वा गुरोरनुमतिं गृहीत्वा तत्रैव तत्र स्वगृहे तिष्ठति, मातृगृहे पितृगृहे अन्यत्र विवाहार्थं किमुच्यते प्रयत्नं कुरुते। यदा विवाहः निश्चयो अभूत् तदा अत्र गुरुकुलात् अनुमतिं गृहीत्वा ब्रह्मचर्यविच्छेदं करोति। विच्छेदमित्युक्ते समाप्तिं। तदा उत्तरस्मिन् दिने विवाहः कर्तुं शक्यते इति, तथा आसीदिति मन्ये, कल्पना। नो चेत् अव्यवस्था भवति इति पूर्वकाले आसीत्। कश्चन नियमबद्धः सन् आचरेत् इत्येव अर्थः नियमः। नैष्टिकब्रह्मचारिणः पुनः गार्हस्थ्य स्वीकारे अधिक नियमो नास्ति, किन्तु ततः नैष्टिकब्रह्मचारी सन्यासी भवितुमर्हति। कुत इति चेत् उभयोरपि सन्यासधर्मत्वात्। नैष्टिकब्रह्मचर्यमस्ति, सन्यासेपि ब्रह्मचर्यमस्ति, तथा अधिकारः अस्ति। अथवा यदि ब्रह्मचर्यं समाप्यते, गृहस्थः वा सन्यासी वा न भवति, मध्यकाले अन्तरालकालः दीर्घः अस्ति चेत् किं कुर्यात्? अत एव पूर्वकाले किमपि प्रायश्चित्तं कृत्वा गृहस्थो भवति अथवा सन्यासी भवति, किमपि प्रायश्चित्तं कृत्वा भवति। प्रायश्चित्तं किमर्थम्? अन्तराले अनाश्रमी अतिष्ठति इति। अनाश्रमित्वेन अवर्तत कञ्चित् कालमिति, तत् अनाश्रमित्वदोषपरिहाराय किमपि प्रायश्चित्तं कृत्वा। प्रायश्चित्तं किमर्थम् इत्युक्ते अनुष्ठानाभावात्। आश्रमनियमः अस्ति चेत् अनुष्ठानं करोति, अनुष्ठाने सति पापक्षयो भवति। नित्यकर्माणि किमर्थं? पापक्षयार्थं। संध्यावन्दनादीनि वेदाध्ययनानि किमर्थं क्रियन्ते इत्युक्ते पापक्षयार्थमेव। यदि तानि न करोति चेत् पापः सञ्चितो भवति, अत एव पापभागी भवति इति। तत् सर्वस्य पापस्य एतावन्तं दीर्घकालम् अनाश्रमित्वेन वर्तमानत्वात् तस्य सङ्कुचित अल्ल किमुच्यते, सञ्चित, दट् सञ्चित पापस्य परिहारार्थं किमपि प्रायश्चित्तं कृत्वा गृहस्थं प्रविशति। तत्र यत्र नियमः अस्ति तत्र प्रायश्चित्तोपि अस्ति, प्रायश्चित्तमपि अस्ति। यत्र नियम एव नास्ति, प्रायश्चित्तस्य अर्थः एव नास्ति। येषु दिनेषु किं कुर्वन्ति? नित्यकर्माणि कुर्वन्ति किं? बहवः ब्रह्मचारिणो न कुर्वन्त्येव। किं तत्? पापपरिहारार्थम्। अत एव पापिनः एव भवन्ति। यदि वैदिककर्माणि संध्यावन्दनादिकं कर्तुं न शक्नुवन्ति, किमपि पौराणिकं नामस्मरणं स्तोत्रपाठं वा कुर्यात्। नामस्मरणं स्तोत्रपाठं गुरुसेवां वा, गुरुसेवा नास्ति चेत् मन्दिरसेवा अथवा यस्य कस्यचित् सेवारूपेण किमपि कुर्यात्। दुरभ्यासात् दूरे तिष्ठेत्। त्यजेत्। दुरभ्यासम् इत्युक्ते पानं, किमपि मधुमांसादि अशनं, ब्रह्मचारिणे निषिद्ध आहारसेवनं न कुर्यात्। किञ्चित् अधः स्वापः। अधः इत्युक्ते भूमौ कटं प्रसार्य तत्र स्वपेत्, न तु मञ्चे न स्वपेदिति नियमः। भूमौ एव स्वपेत्, न तु कटे इति। न तु भूमौ इत्युक्ते कटे स्वपेत्, न तु मञ्चोपरि इति किमर्थं नियमः? कुत्र अस्ति? अहं परह्यः शतपथब्राह्मणम् अपठम्। तत्र प्रारम्भे एव वदति, गृहस्थस्य वा यस्य कस्यचित् यज्ञकाले यज्ञदीक्षां गृहीत्वा भूमौ एव शेते। भूमावेव शयनं किमर्थं? किं कारणम् इत्युक्ते तत्र अर्थं वदति, अग्निहोत्रात् अधः शयितव्यम्। अधः शयितव्यं किमर्थम् इत्युक्ते अग्निहोत्रं पूज्यम्। अत एव पूज्यस्य समानस्थाने न स्थित्वा तत्र अधः। किमर्थम् इत्युक्ते तस्य सेवारूपेण, अग्निहोत्रस्य सेवारूपेण भक्तिरूपेण अधःशयनं भवति। अधःशयने भावः अस्ति, ए फीलिङ्ग् अस्ति। अहो, अहम् अग्निहोत्रं वा, देवतां वा, गुरुं वा,
पूजयामि अर्चयामि, अत एव तेषां सकाशात् अहम् अधः एव शयामि, तेन किं भवति, तेषां सेवा भवति, आराधनं भवति इति। अधश्शयने आराधनं सेवा भवति इति शतपथब्राह्मणे अस्ति। यथा मया ह्यः उक्तं, यद्यपि रिकार्ड् न कृतं ह्यस्तनपाठे, सर्वत्र वेदेषु संहिताब्राह्मण अरण्यकादिषु अस्मत् आचाराणां तात्पर्यं किमर्थम् आचारः क्रियते इति सर्वे ते आचाराः यज्ञयागादीनाम् अङ्गभूता एव। अत्र मन्वादिस्मृतिषु आधुनिकसमाजे ये आचाराः दृश्यन्ते, एते आचाराः सर्वेपि इत्युक्ते बहवः आचाराः यस्य कस्यचित् यज्ञस्य अङ्गभूता एव। तन् अङ्गानेव पृथक् गृहीत्वा एकः जीवनव्यापारः, जीवनक्रमः दत्तः। तत् यज्ञस्य अङ्गभूताः ते आचाराः। तस्य यज्ञात् विच्छिद्य इत्युक्ते यज्ञाचरणं न भवति, यज्ञस्य अनुष्ठानं न भवति, किन्तु तान् अङ्गभूतान् आचारान् पृथक् कृत्य तान् एकक्रमेण स्थापयित्वा आधुनिकजीवने ते अनुष्ठीयन्ते। आधुनिकजीवने नास्ति, किञ्चित् पूर्वकालजीवने, किञ्चित् पूर्व इत्युक्ते मम बाल्यकाले आसन् बहवः एवम् आचारनिष्ठाः एव आसन्। येषु दिनेषु पृच्छन्ति एतेषां नियमः कुत्र अस्ति, बहवो न जानन्ति। वयं सामान्य प्रायः सर्वेपि न जानन्त्येव। एतेषां विधिः कुत्र इत्युक्ते मन्वादिस्मृतीः दर्शयन्ति। अत्र मनुस्मृतौ अस्ति, याज्ञवल्क्यस्मृतौ अस्ति। मनुयाज्ञवल्क्यस्मृतिषु अपि कुत्र तेषामपि मूलं किम् इत्युक्ते यज्ञयागादिषु अस्ति। ब्राह्मण आरण्यकेषु एव दृश्यते। एते मनुयाज्ञवल्क्यादिस्मृतिषु ये आचाराः ब्रह्मचारिणां, गृहस्थानां, सन्यासिनां सर्वेषां ये आचाराः दृश्यन्ते, ते सर्वेपि ब्राह्मण आरण्यकेषु विविधयज्ञस्य अङ्गभूतेषु ते आचाराः दृश्यन्ते। तान् पृथक् कृत्य क्रमेण स्थापयित्वा आधुनिकजीवने आचरणाय दत्तः अस्तु नाम। एवं अत्र तात्पर्यं पश्य, यः कश्चन नियमबद्धः तिष्ठेत्। सामान्यनियमः यदि वैदिकसन्ध्यावन्दनं कर्तुं न शक्नोति, कुतः इति चेत् जलमपेक्षितम्, उत्तमं किमुच्यते, उत्तमवस्त्रं, शुचिवस्त्रम् इत्युक्ते मडिवस्त्रं धारणीयं, तदैव सन्ध्या कर्तुं शक्यते। एतत् सर्वम् एषु दिनेषु न युज्यते चेत् यत्रापि उपविशसि तत्रैव उपविश्य पौराणिकस्तोत्रं पठ, किन्तु नियमबद्धतया पठनीयम्। अन्ते प्रतिनित्यम् इत्यर्थः। प्रतिनित्यम् अवश्यं स्तोत्रं पठित्वा नामस्मरणं कृत्वा अथवा जपं वा कृत्वा अनन्तरं भोजनादिकं कुर्यात्। तेन किं भवति, पौराणिकदीक्षा वा भवति। येषु दिनेषु पौराणिका, तान्त्रिका, वैदिका यस्य कस्यचिदपि दीक्षां गृहीत्वा एव आचारे तिष्ठेत्, किन्तु आचाररहिताः तिष्ठन्ति। कुतः इति चेदित्युक्ते गुरुणा वक्तव्यम् अथवा विद्यालये वक्तव्यं। विद्यालये एतन्न वदन्ति। तेषां पञ्चपर्याय तेषां तत् किमुच्यते, नमाज़् पठनम् अथवा अन्यस्य प्रतिशुक्रवारे वा किमपि तेषाम् अस्ति। अस्माकं नास्त्येव नियमः। अत्र द्विजश्चेत् सन्ध्यावन्दनादिकं वैदिकमन्त्रपूर्वकं कुर्यात्। अन्यैरपि सन्ध्यावन्दन इति नाम तिष्ठतु नाम, किन्तु स्वस्व अधिकारेण ते पञ्चमवेदिनः असि, द्विजाः चतुर्वेदिनः, अन्येपि अद्विजाः पञ्चमवेदिनः, महाभारतपुराणादि वेदवन्तः ते। अत एव तेषां श्लोकान् सङ्गृह्य, श्लोकान् विविध किमपि प्रार्थनारूपश्लोकान् विविध सङ्गृह्य तेषामपि किमपि सन्ध्यावन्दनरूपेण साधनं दद्यात्। तत्र योगासनं, जपः, किमपि स्तोत्रपठनं, नामस्मरणादिकं प्रतिदिनं कञ्चित् कालं किमुच्यते 5 निमेष अथवा 20 निमेषकालं वा किमपि कुर्यात्। अधिकमपि चेत् अर्धघण्टापर्यन्तं कुर्यात् चेत् उत्तमः एव, साधुरेव। सर्वस्य विद्यात् प्रमुखतया ये विद्यायां तिष्ठन्ति, विद्यालये शूद्राः अपि चेत् विद्यालये ये पठन्ति तैरवश्यम् एवं कार्यं। ये विद्यालयं न गच्छन्ति, केवलं सेवायां रताः भवन्ति, ते सेवाम् एव
साधनत्वेन गृहीत्वा श्रद्धया भक्त्या सेवामेव कुर्यात्। सेवामात्रेणापि मनश्शुद्धिर्भवति, पापक्षयो भवति, मनश्शुद्धिर्भवति। सेवायाम् एकाग्रता भवति, इन्द्रियन् मनो निग्रहः भवति, निरभिमानत्वम् अभिमानत्यागो भवति, पापक्षयो भवति। सेवायां वा प्रवृत्तो भवेत्, सेवायां वा प्रवर्तेत, किन्तु न सेवायां प्रवर्तते, नित्यकर्माणि वा न करोति। तर्हि उभयभ्रष्टः एव, पौराणिकं वा न करोति, वैदिकं वा न करोति। यस्य वैदिके अधिकारः स अवश्यं वेदोक्तकर्माणि वेदोक्तं मन्त्रपूर्वकं कुर्यात्, नो चेत् पुराणोक्त श्लोकपूर्वकं मन्त्रपूर्वकं कुर्यात्, अथवा सेवां वा कुर्यात्। त्रीणि साधनानि पूर्वकाले शूद्राणां यस्य मन्त्रादिकानि नासन्, तत्र ते सेवायां रताः भवेयुः। प्रातःकाले 5 उत्थाय सेवायां सेवा इति गुरुणा उक्तं कुर्वन्ति। अत्र किं भवति, गुरवः इत्युक्ते ब्राह्मणादयः ये शास्त्रोक्तकर्मसु रताः भवन्ति, तेषां सेवनेन किं भवति, सः शास्त्रोक्तकर्माणि आचरति, पुण्यात्मा भवति। तस्य सेवनेन किं भवति, अयमपि पापरहितो भवति, अस्यापि पापक्षयो भवति। स्त्रीणामपि तथैव, पतिसेवया पतिसन्ध्यावन्दनादिकं मन्त्रपूर्वकं करोति, तस्य सेवया इयमपि पापरहिता भवति, शुद्धा भवति। एवं व्यवस्था अस्ति। साधनरहितः न कश्चन तिष्ठेत्। हिन्दू इत्युक्ते साधन, यः कश्चन साधनं, चण्डालोऽपि वा शूद्रोऽपि वा यस्य कस्यचित् यत्किमपि साधनं कुर्यात्, साधनरहितः न कश्चन तिष्ठेत्। किन्तु साधने भेदः अस्ति हिन्दूधर्मे। द्विजानाम् एकविधं साधनं, शूद्राणाम् अन्यत्, स्त्रियां पुनः चण्डालस्य विविधसाधनानि सन्ति। किन्तु यत्किमपि साधनं सर्वस्य भवत्येव। साधनरहितः न कश्चन तिष्ठेत्, अयं नियमः। तत्तत् साधनं पृथक् भवेत्, भिन्नं भवेत्, किन्तु यत्किमपि नित्यकर्म सर्वस्य स्यात्, यत्किमपि नित्यकर्म सर्वस्य भवेत्। सर्वस्य भवेदिति इत्युक्ते येषु दिनेषु RSS जनाः, सङ्घजनाः इत्यादिकं मन्यन्ते, सर्वैरपि वेदमन्त्राः पठनीयाः, सर्वैरपि संध्यावन्दनं कार्यं, सर्वैरपि कार्यम् इत्युक्ते यथा मुसल्मानाः कुर्वन्ति तथैव सर्वेपि एकत्रीभूय एकस्मिन् स्थाने आगत्य एकस्मिन्नेव दिने प्रतिदिनम् एवं कर्तव्यम् इति ते मन्यन्ते। इत्युक्ते एकरूपताम् इच्छन्ति। अवगतं? तत्र एकरूपता, यूनिफार्मिटी इच्छन्ति, न तु यूनिटी, एकरूपता। तत्र सर्वे अपि संध्यावन्दनं कुर्युरित्युक्ते तस्मिन्नेव काले वाहनं चलति, बस् वाहनं वा ट्रेन् वाहनं वा, तत्र ट्रेन् चालकः बस् चालकः किं करोति, बस् प्रयाणं विरम्य तस्य संध्यावन्दनं करोति किम्, अन्यः सेवा कथं कुर्यात्। अत एव पूर्वकाले स्त्रीशूद्राणां सेवा, द्विजानां शास्त्रोक्त अनुष्ठानं। तेन किं भवति, स्त्रीशूद्राः द्विजानां सेवया ते अपि पुण्यं प्राप्नुवन्ति, पापक्षयं कुर्वन्ति, किन्तु ते सेवायां रताः भवन्ति। तेन किं भवति, तेषामपि साधनं भवति, एतेषां भवति, परस्परपूरकं, परस्परसहायकं भवति। ते सेवायां, अत एव गृहकार्यं, स्नानादिकं गृहकार्यं कर्तव्यं किं, ते अपि संध्यावन्दने रताश्चेत् गृहे प्रातःकाल प्रातराशः टिफिन्, प्रातराशः मार्निङ्ग् ब्रेक्फास्ट् कथं सिद्धं भवति। यदि सापि संध्यावन्दनं जपं करोति चेत् प्रातराशः विलम्बो भवति। अत एव तस्य प्रातराशस्य सज्जीकरणमेव तस्याः धर्मः। स्त्रीणां धर्मः तथैव अस्ति। तेषां सेवाधर्मः एव। सेवा अपि किमर्थं, देवार्थं वा अथवा ब्राह्मणार्थं वा एवं सेवा क्रियते चेत् श्रद्धाभक्त्या, न तु लौकिकभोगार्थं। लौकिकभोगार्थं न सेवा, किन्तु श्रद्धाभक्तिपूर्वकं। तथा कृते चेत् तादृशं कर्म तस्य नित्यकर्म भवति। तत् पापक्षयं करोति, तस्य पुण्यं सम्पादयति, तस्य साधनं भवति, इन्द्रियनिग्रहः, मनोनिग्रहः सर्वं भवति। शूद्रस्यापि तथैव। एवं विविधसाधनानि दत्तानि, तेन किं भवति, व्यवहारः प्रवर्तते।
यदि सर्वे अपि एकमेव साधनं कुर्वन्ति व्यवहारः स्तब्धो भवति। व्यवहार कथं प्रवर्तते अಲ್ಲ ವ್ಯವಹಾರ ನಿಂತೇ ಹೋಗಿಬಿಡ್ತದೆ। अतएव सामाजिक व्यवहारार्थं विविधजनाः विविधकर्माणि दीयन्ते, किन्तु यत्किञ्चित् साधनं भवेत् सर्वस्य, तावदेव तात्पर्यम्। यत्किमपि साधनं नित्यकर्मरूपसाधनं भवेत्, तत् साधनेन विना भ्रष्टो भवति, सञ्चितपापी भवति, तस्य पापः सञ्चितो भवति, पुण्यसम्पादनं न भवति, पापबाहुल्यं भवति, तेन किं भवति, भ्रष्टो भवति, अशुद्धो भवति, संस्कारहीनो भवति। अयं हिन्दूधर्म। अतएव सर्वस्य साधनं भवेत्। साधनं सेवारूपं वा भवेत्, पौराणिकसाधनं वा भवेत्, पुराणोक्तसाधनं वा, वेदोक्तसाधनं वा, सेवारूपं वा, येषु त्रिषु यः कश्चन भवेत्। अलसो न भवेत्, अलस इत्युक्ते सोमारि, अलसो न भवेत्, अथवा शास्त्रादेशस्य धिक्कारं न कुर्यात्, ಅಂದರೆ अहङ्कारेण धिक्करोति। अलसो वा भवति, न अलसः भवेत्, न अहङ्कारेण धिक्कुर्यात्, किन्तु साधनेषु वैविध्यम् अस्ति। अन्यतमं साधनम् एकं गृहीत्वा तस्मिन्नेव रतो भवेत्। अयं हिन्दूधर्मः। एते मन्यन्ते हिन्दूनां साधनमेव नास्ति, अथवा केचन मन्यन्ते यथेष्टं कुर्यात् न कुर्यात्, स्वातन्त्र्यमस्ति, साधनं कुर्यात् न वा कुर्यात्, नास्तिको वा भवेत्, यत्किमपि भवेत् तत् स हिन्दूधर्मः। तथा नास्ति कुत्रचिदपि नास्ति। यथेष्टम् आचरेत् स एव हिन्दूधर्मः इति नास्ति कुत्रचिदपि। शास्त्रोक्तसाधनविना न कश्चन तिष्ठति। तथा यदि कश्चन तिष्ठति चेत् सः भ्रष्टो भवति। भ्रष्टः भ्रष्टं दूरे त्यजेत्। भ्रष्टस्य स्पर्शनं न कुर्यात्, तेन सह निवासं न कुर्यात्, तेन सहवासो न भवेत्। यदि भ्रष्टः स्वकीयधर्माचरणं न करोति चेत् स शूद्रो वा ब्राह्मणो वा यः कश्चन स्वकीयधर्मान्, आश्रमधर्मान्, वर्णधर्मान् अनाचर्य अननुष्ठाय पतितो भवति चेत् स दूरे स्थापयेत्, तेन सह व्यवहारं न कुर्यात्। व्यवहारम् इत्युक्ते शास्त्रीयकर्मसु सह पौरोहित्यं न कुर्यात्, सह पङ्क्तौ भोजनं न कुर्यात्, तस्य स्पर्शेण पवित्रकार्याणि न कुर्यात्। लौकिककार्ये न दोषः, किन्तु शास्त्रोक्तपवित्रकार्येषु तस्य स्पर्शो न भवेत्। शास्त्रोक्तकार्येषु एव, लौकिककार्येषु स्पर्शो भवति। यदि वाहनम् आरुह्य, रैल् बस् यानम् आरुह्य तेन सह प्रयाणं करोति चेत् न दोषः। तत्र प्रयाणे न दोषः, लौकिककर्मणि तस्य स्पर्शः न दोषः, किन्तु शास्त्रीयकर्मणि, पवित्रकर्मणि तेन सह व्यवहारं न कुर्यात् इति। अत एव चण्डालस्पर्शं न कुर्यात्, चण्डालं न पश्येत् इति यत्र यत्र अस्ति। पवित्रशास्त्रोक्तकर्मणाम् आचरणकाले स्पर्शनं वा दर्शनं वा न कुर्यादिति तस्य निषेधः अस्ति। न कि चण्डाल इत्युक्ते अन्येषामपि यो भ्रष्टः पतितः, सर्वेषां पतितानां वा चण्डालस्य वा उभयोरपि एकरूपमेव। शास्त्रोक्तकर्मणाम् आचरणकाले स्पर्श न कुर्यात्, दर्शनं न कुर्यात्। लौकिककर्मणि नास्ति भेदः, लौकिककर्मणि स निषेधो नास्ति। अत्र पश्य, नियमं पश्य, यत्किमपि साधनं कुर्यात्, साधनात् भ्रष्टः किं भवति, प्रतिदिनं मनुष्यस्य पापानि भवन्त्येव। ज्ञाततया अज्ञाततया यत्किमपि पापं प्रतिदिनम् अहं प्रातरुत्थानकालात् आरभ्य पुनः निद्रागमनपर्यन्तं किम् अकरवम् अहम् इति एकस्मिन् पत्रे लिखिते सति तत्र कतिवारमहं निन्दाम् अकरवम्, असत्यम् अनृतम् अवदं, कस्यचित् कस्मैचित् कोपम् अकरवम्, एवं दृष्टे सति पापकर्माणि बहूनि जातानि भवन्ति। यदन्नात् कुरुते पापं तदन्नात् प्रतिमुच्यते, यद्रात्र्यां कृतं पापं तद्रात्र्यां प्रतिमुच्यते इत्युक्ते तस्मिन् दिने आचरितकर्मणां क्षयार्थं, पापक्षयार्थं सायं सन्ध्या, रात्रौ कृतपापानां क्षयार्थं प्रातः सन्ध्या, प्रतिदिनं किमपि अल्पं विशेषपापार्थं विशेषप्रायश्चित्तं, किन्तु सामान्यपापार्थं सामान्यप्रायश्चित्तं तु सन्ध्यावन्दनमेव पापशोधकं भवति।
अयं नियमः, दिस् इस् द प्रिन्सिपल् इन् इट्. एतद् अनवगम्य यत्किमपि कुर्वन्ति. अत एव प्रातः सूर्योदयकाले न चेत् किञ्चित् विलम्बेन वा कुर्यात्. किमर्थं? पापक्षयार्थं. किञ्चित् विलम्बेन वा अवश्यं कुर्यात् तस्मिन् दिने. कुत इति चेत् तस्मिन् दिनस्य तद्दिनस्य अतीतदिनस्य पापक्षयार्थम्. अयं नियमः सर्वैरपि कार्यः. वैदिकं न चेत् पौराणिकं, न चेत् सेवा. किन्तु एवं न कुर्यात्. एकस्मिन् दिने वैदिकं करोमि, द्वितीयस्मिन् दिने पौराणिकं करोमि, तृतीयस्मिन् दिने सेवां करोमि, पुनः कस्मिन् दिने एकस्मिन् दिने एकं, द्वितीयस्मिन् दिने एवं कृते चेत् अव्यवस्था भवति. तत् आत्मनः मनसि अपि संस्कारः न जायते. अत एव प्रतिदिनं यदि वैदिकं गृह्णाति चेत् प्रतिदिनं वैदिककर्माण्येव कुर्यात्. अथवा पौराणिकं पौराणिकस्तोत्रपारायणादिकं कर्तुम् इच्छति चेत् अतिरिक्तं कुर्यात्. अतिरिक्तम् इत्युक्ते अडिशनल्. आदौ यदि वेदे अधिकारः अस्ति, द्विजः अस्ति, वेदमन्त्रपूर्वकं संध्यावन्दनं गायत्रीजपं कृत्वा अवशिष्टकाले इतोपि पौराणिकस्तोत्रपारायणं वा नामस्मरणादिकं वा किमपि अन्यत् कुर्यात्. ग्रन्थपारायणं वा रामायणं पुराणादि पारायणं वा किमपि कुर्यात्. किन्तु तत् अतिरिक्तं साधनम्, एडिशनल्. किमुच्यते तत् ब्रह्मयज्ञम् इत्युक्ते शास्त्राध्ययनं, शास्त्रपठनं ब्रह्मयज्ञम् उच्यते. वेदपठनं ब्रह्मयज्ञं. कुत्रचित् पुराणे अस्ति, याज्ञवल्क्यस्मृतौ अस्ति, अग्निपुराणे अस्ति, पुराणानां पारायणमपि ब्रह्मयज्ञवद् भवति, पुण्यं भवति इति. यथा वेदमन्त्रस्वाध्यायः, स्वाध्यायेन ऋषितर्पणं, स्वाध्यायेन ऋषियज्ञः न ब्रह्मयज्ञो भवति, तेन ऋषयः तृप्यन्ति इति. येन सस्वरं वेदाध्ययनं न कृतं तेन किं कृतं? संध्यावन्दनं कृत्वा गायत्रीजपं कृत्वा अवशिष्टकाले किमपि पौराणिकग्रन्थस्य पारायणं, रामायण पुराणादिक पारायणं कुर्यात् कञ्चित् कालं. तत् ब्रह्मयज्ञ अन्तर्भवति. तेन ब्रह्मयज्ञफलं तस्य भवति इति पुराणे उक्तमस्ति. तथा वा कुर्यात्. अथवा आधुनिकशूद्राः वा ते किमपि पुराणं गृहीत्वा प्रतिनित्यं पारायणवत् कुर्यात्. तेन किं भवति? तस्य ब्रह्मयज्ञं भवति. तत् यस्य यस्मिन् अधिकारः तत् कुर्यात्. किन्तु येषु दिनेषु किं कुर्वन्ति? स्वातन्त्र्यम् इत्युक्ते कुर्यान्न वा कुर्यात् इत्यर्थं न इति मन्यन्ते. नो, तथा नास्ति. येषु त्रिषु साधनेषु वैदिकं, पौराणिकम् अथवा सेवा, त्रिषु अन्यतमम् अवश्यं कुर्यात्. तत्र विकल्पो अस्ति, ಅಂದರೆ साधने विकल्पो अस्ति, किन्तु साधनराहित्यविकल्पो नास्ति. पश्य, साधनेषु विविधसाधनेषु विकल्पः अस्ति, किन्तु साधनराहित्यम् अन्यतमं विकल्पो न भवति. अन्यतमः विकल्पो न भवति. स विकल्पः हिन्दूधर्माय न दत्तः, कुत्रचिदपि न दत्तः एव. ಇದು ಆಗಬೇಕು. यदि वैदिकमन्त्र कर्माणि कर्तुं प्रवृत्तश्चेत् तदेव कुर्यात् प्रतिदिनम्. एकस्मिन् दिने एतत्, एकस्मिन् दिने पुनः एतत् इति परिवर्तनं न कुर्यात्. वैदिकं कुर्यात् चेत् प्रतिदिनं वैदिकमेव कुर्यात्. अथवा पौराणिकं चेत् प्रतिदिनं पौराणिकं कुर्यात्. अथवा सेवारूपं चेत् अशिक्षितः शास्त्राणि न जानाति अथवा कर्तुं वा न शक्नोति चेत् अस्तु, सेवां वा कुर्यात्. किन्तु श्रद्धाभक्त्या सेवां साधनवत् नित्यकर्मवत् कुर्यात्. नित्यकर्मवत्. सेवा इत्युक्ते किमुच्यते? व्यापारं सेवा न भवति. अन्ते धनार्थं करोति चेत् सेवा न भवति. सेवा भक्त्या कुर्यात्, तदैव सेवा भवति, नित्यकर्म भवति. इति प्रतिदिवसं नित्यकर्म किमुच्यते? द्रव्यं न गृहीत्वा केवलं सेवारूपेण कुर्यात्, तदैव नित्यकर्म भवति. तथा प्रतिदिवसं कञ्चित् कालं प्रातःकाले, सायङ्काले सेवां कुर्यात्. सेवायां रतश्चेत् यथा निष्कामसेवां कुर्वन्ति, निष्कामकर्म, तथैव ये सेवायां प्रवृत्ताः, सेवारताः, ते अपि किमुच्यन्ते? वेतनविषये आग्रहं कृत्वा एतावद्वेतनं मह्यं दद्यात् इति पूर्वं निश्चित्य तथा कुर्वन्ति. तत्र निष्कामसेवा न भवति. किन्तु निष्कामसेवा इत्युक्ते सेवां करोति, ते एव धनं यत्किमपि ददति.
यद् ददति तत् आक्षेपम् अकृत्वा तत् यथा दत्तं गृह्णाति, यथा दत्तं गृह्णाति आक्षेपम् अकृत्वा तदैव प्रसादमिति। तथा चेत् तस्य कर्मयोगो भवति। तथा कर्म आचरणं तेषां कर्मयोगो भवति। एवं साधनत्रयं हिन्दूनामस्ति, वैदिक, पौराणिक अथवा सेवारूप। अन्यतमं कुर्यात् अथवा अलसः सोमारि आगुवदु अथवा धिक्करोति, शास्त्रं धिक्करोति, अथवा किमपि शास्त्रनिषिद्धकर्मणि रताः। किमुच्यते, रात्रौ पीयते चेत् प्रातरुत्थाय कर्तुं सेवां कर्तुं न शक्नोति, अथवा किमपि किमुच्यते कर्म वा, शास्त्रोक्तकर्म वा, सेवायां वा सेवा वा कर्तुं न शक्नोति। पीत्वा आयाति चेत् कथं कर्तुं शक्नोति? अयं तु दुष्टः पतितः, शूद्रोऽपि पतितो भवति। यदि सेवाकार्यं परित्यज्य सेवाकार्यं श्रद्धया भक्त्या आचरति चेत् स सत्शूद्रः साधनसम्पन्नो भवति। नो चेत् सोऽपि शूद्रधर्मादपि पतितो भवति। पतितश्चेत् पापीयान् भवत्येव, पापक्षयो न भवति। एवं दीर्घकाले स्थिते किञ्चित् एकस्मिन् दिने एवं वर्तते चेत् तस्मिन् दिने किञ्चित् पापं भवति। पुनः द्वितीयदिने, तृतीयदिने एवं दीर्घकालं करोति चेत् दीर्घेन कालेन तत् किमुच्यते शनैः पापं सञ्चितं भवति। दीर्घकालेन सप्ताहमात्रे वा 10 दिनेषु वा अथवा मासपर्यन्तं वा स्वकीय नित्यकर्माणि परित्यजति चेत् मासानन्तरं प्रायश्चित्तमस्ति। किन्तु दीर्घकालं षण्मासं वा अथवा वर्षं वा न करोति चेत् तत्र प्रायश्चित्तं नास्ति इति शास्त्रेण उच्यते। प्रायश्चित्तं नास्ति इत्युक्ते पापं तावत् किमुच्यते बृहत् परिमाणेन पापं बाहुल्येन सञ्चितमस्ति, पापं बाहुल्येन सञ्चितमस्ति। तत् केनचिदपि प्रायश्चित्तेन तत् अपहर्तुं न शक्यते, अपनेतुं न शक्यते। केन किं भवति? पातित्यमेव आपद्यते। प्रायश्चित्तेनापि अपनेतुम् अशक्यपरिमाणं पापं भवति चेत्, प्रायश्चित्तेनापि अपनेतुमशक्यपरिमाणं पापम् अस्ति चेत् स पतितः एव मन्येत। किं कुर्यात्? पतितः एव मन्येत। अत एव पूर्वकाले अलसः दीर्घकालम् अलसः तिष्ठति, दीर्घकालं शास्त्राणि धिक्करोति, शास्त्रं वा गुरुं वा देवतां वा धिक्कृत्य जीवति, अहङ्कारी। तदा दीर्घकालं जीवति चेत् 6 मासानि वा वर्षं वा सः केनचिदपि प्रायश्चित्तेन शुद्धीकर्तुं न शक्यते। विरलतया अस्ति, तस्यापि विरलतया अस्ति। यथा वाल्मीकिवत् दीर्घकालं पापिष्टोपि नारदस्य अनुग्रहवशात् शुद्धः अभूत्। किन्तु मनुष्याणां सहस्रेषु वत् वाल्मीकि सहस्रेषु एकः एव, न तु सामान्यतया सर्वेषां नियमः कर्तुं न शक्यते। बहूनाम् एकः, कश्चन विरलतया सहस्रेषु एकः, सहस्रेषु एक न केवलं सहस्रेषु, शतसहस्रेषु एकः, लक्षजनेषु कोटिजनेषु एको भवति। तथापि शुद्धो भवितुं शक्नोति। तादृश महनीय महात्मनां ऋषीणाम् अनुग्रहात् शुद्धो भूत्वा सः पुनः स्वकीयं किमुच्यते नष्टं वर्णं प्राप्नुयात्, नष्टं वर्णं प्राप्नुयात्। दीर्घकालानन्तरमपि नष्टं वर्णं प्राप्नुयात्। यदि तावत् परिमाणेन प्रायश्चित्तं करोति, तपः आचरति चेत्, दीर्घकालं तपः आचरति चेत् नष्टं वर्णं प्राप्नोति, नष्टम् आश्रमं पुनरपि प्राप्नोति। अयं नियमः शास्त्रनियमः। पश्य, हिन्दवाः न जानन्ति अथवा जानन्तोपि उपेक्षन्ते, ते मन्यन्ते हिन्दूनां नियमो नास्ति, यत्किमपि कुर्यात्, स्वकीय नित्यकर्माणि न कुर्यात् चेदपि हिन्दू भवति। तथा नास्ति नियमः। येषु 3 अन्यतमं साधनम् अवश्यं कुर्यात्। अस्मत् समाजं पश्य, युष्मत् सह विद्यार्थिनो वा पश्य, एतेषु 3 अपि अन्यतमं साधनं कुर्वन्ति। तर्हि कियन्तं कालं? दीर्घकालम् अभूत्, वर्षादधिकमेव। तेन किम् अभूत्? पापः सञ्चितः अभूत्,
पापं सञ्चितमभूत् तेन किं भवति? भ्रष्टत्वमेव आयाति। स्वकीयवर्णात् भ्रष्टत्वमेव आयाति। तदेव दृश्यते, बहूनां भ्रष्टता एव दृश्यते। अस्मात् आत्मरक्षणाय किमपि व्यापारः, किमपि प्रयत्नं न दृश्यते। पितृभ्यां वा अथवा गुरुभिः वा अन्यैः शास्त्रविद्भिः अस्मत् समाजे पवित्रता रक्षणीया, पापक्षयः समाजस्य सर्वजनानां तत्तत् साधनं। अथवा RSS इति किं कुर्वन्ति? सङ्गादिकं किं कुर्वन्ति? सर्वस्य एकरूपमेव साधनम्। एकरूपं कृते एव एकरूपमिति लौकिककारणात् न तु पापक्षयार्थं न वदन्ति। सर्वैरपि वेदपठनीय। किमर्थं? वयं हैन्दवाः इति प्रकटनाय, हैन्दवत्वप्रकटनाय, अस्माकम् एकीभवनाय कुर्वन्ति। एकीभवनं हैन्दवत्वप्रकटनम् उभयमपि लौकिकमेव। लौकिककारणार्थं वेदमन्त्रान् पठन्ति किम्? अथवा शास्त्रेषु श्रद्धया, देवेषु श्रद्धया, पुण्यार्थं स्वकीयधर्म इति धर्मबुद्ध्या श्रद्धया भक्त्या कुर्वन्ति किम्? साधनं श्रद्धाभक्त्या साधनं कुर्वन्ति अथवा केवलं किमुच्यते लौकिकप्रयोजनार्थं समैक्यतार्थं कुर्वन्ति किम्? समैक्यता कृते तत् शास्त्रीयकर्म न भवति, पुण्यकर्म न भवति, लौकिककर्म भवति। किन्तु वैदिकशास्त्राणि लौकिकप्रयोजनाय किमर्थं प्रयुञ्जीत? शास्त्राणि शास्त्रीयफलार्थं शास्त्रोक्त अधिकारी कुर्यात्। वेदशास्त्र अध्ययनं तत् शास्त्रोक्त अधिकारी शास्त्रोक्तफलाय पुण्याय कुर्यात्। किन्तु लौकिकफलाय करोति चेत् शास्त्रस्य अवमाननं भवति, अपमानः भवति, शास्त्रस्य अप्रामाण्यं भवति, शास्त्रस्य धिक्कारे दुरुपयोगे पापमेव जायते। ते लौकिकप्रयोजनार्थं सर्वेपि वयम् एकरूपाः अत एव वेदं पठामः इत्युक्ते वेदपठनं लौकिकप्रयोजनाय। एते एव भ्रष्टाः, दुष्टाः, शास्त्रविरोधिनः, हिन्दूधर्मविरोधिनः इति मन्तव्याः। शास्त्रं धिक्कृत्य, शास्त्रार्थम् अन्यथा कृत्य यथेष्टम् आचरन्ति, लौकिकप्रयोजनाय शास्त्रम् उपयुञ्जते। किमिदं शास्त्रमार्गः? किमयं शास्त्रमार्गः? शास्त्रोक्तपन्था एवं न भवति। अतएव कर्माणि कुर्यात्, नो चेत् भ्रष्टो भवति। अतएव अधिकारभेदानुगुण्येन यथा विकलाङ्गो भवति चेत् तस्य अन्यं साधनं ददाति, किन्तु किमपि साधनं भवेत्, साधनरहितः न तिष्ठेत् इत्येव हिन्दू अस्ति। किन्तु साधनानि अत्र मयोक्तानि त्रिविधानि सन्ति: वैदिकम् अथवा पौराणिकतान्त्रिकं, तृतीयं तु सेवा। सेवा इत्युक्ते सेवां सेवावत् कुर्यात्। सेवामपि अहङ्कारेण करोति चेत् सेवा न भवति। श्रद्धया भक्त्या कस्य सेवां कुर्यात्? यो शास्त्रीयकर्माणि आचरति तस्य सेवां कुर्यात्। मातापित्रोः अथवा गुरोः अथवा मन्दिरे अथवा अन्यस्य ब्राह्मणस्य यो शास्त्रकर्मणि रतः तादृशब्राह्मणस्य सेवां करोति चेत् तस्य नित्यकर्म भवति, तस्य पुण्यमायाति। एवं पश्य, एतत् हिन्दूधर्मः, अयं हिन्दूधर्मः, एष धर्मः सनातनः इति अस्मत् शास्त्रेषु अयं वाक्यम् असकृदायाति। श्रुतमिदं वाक्यं रामायणे असकृदायाति। इदं वाक्यम् अन्यत्रापि आयात्। एष धर्मः सनातनः, अयं सनातनो धर्मः। किन्तु एतत् न जानन्ति। ते मन्यन्ते यथा क्रिस्तुमते, क्रिस्तुजनसमुदाये, मुस्लिं समुदाये एकमेव साधनं सर्वेषाम् अस्ति, तथा अस्माकम् अस्ति चेत् स एव धर्मः इति मन्यन्ते। किन्तु तथा नियमो नास्ति। सर्वेषाम् एकरूपं साधनं चेद् अस्ति चेदेव तत् धर्मो भवति, नो चेत् पक्षपातः, अन्यायः, अधर्मः इति मन्यन्ते। अहो, भिन्नभिन्नसाधनमस्ति चेत् अधर्मो भवति किम्? शूद्रस्य सेवाधर्मः, अन्यस्य किमुच्यते पौराणिकसाधनानि अथवा अधिकारिणां वैदिकसाधनानि, एवं विविधसाधनानि विविधजनेभ्यः दत्ते सति विविधसाधनेषु विविधजनेषु दत्ते सति अधर्मो भवति किम्? ते मन्यन्ते शास्त्रोक्तमपि अधर्मं मन्यन्ते।
यदि सर्वेपि एकं कार्यं कुर्वन्ति सत् धर्मं मन्यन्ते। शास्त्रोक्तकर्माणि लौकिकप्रयोजनाय कुर्वन्ति चेत् तं धर्मं मन्यन्ते। धर्मान् यथाशास्त्रोक्तं यथाशास्त्रं कुर्वन्ति चेत् स तु अधर्मः इति मन्यन्ते। अयम् एतेषां धर्मबुद्धि पश्य कथमस्ति। These fellows have become another Musalmans only. ಅಲ್ಲವೇ? మరి ఇది ಏನು ಬುದ್ಧಿ ನೋಡಿ, ಅಶಾಸ್ತ್ರೀಯಂ ಕರ್ಮ. ಓ ದೇಶಕಾಲಂ ಬಟ್ ದೇಶಕಾಲಾನುಗುಣ್ಯೇನ ಅನುಕೂಲಮೇವ ಅಸ್ತಿ. ಯಥಾ ಮಯೋಕ್ತಂ ಏತಾವತ್ ಪರ್ಯಂತಂ ದೇಶಕಾಲ ಪರಿವರ್ತಿತ ದೇಶಕಾಲ ವಿರುದ್ಧಮಸ್ತಿ ಕಿಂ? ದೇಶಕಾಲ ವಿರುದ್ಧಂ ನಾಸ್ತಿ, ದೇಶಕಾಲಾನುಗುಣಮೇವ ಅಸ್ತಿ. ಶಾಸ್ತ್ರೋಕ್ತಂ ದೇಶಕಾಲಾನುಗುಣಮೇವ ಅಸ್ತಿ. एतस्मिन् कालेपि अनुष्ठातुं शक्यमस्ति। शक्यानुष्ठानं साधनमिदम्। एतस्मिन् कालेपि शक्यानुष्ठानं साधनम्। अस्मज्जनाः तदर्थम् इतोपि लौकिक अनुकूलतां न करोति। किञ्चित् लौकिक अनुकूलतां कुर्यात्। गृहे वा विद्यालये वा किञ्चित् लौकिक अनुकूलतां सम्पादयेत् शास्त्रोक्तसाधनस्य अनुष्ठानाय। लौकिक अनुकूलताम् इत्युक्ते ಅವರು एक्स्टर्नल व्यावहारिक किञ्चित् लिटिल अड्जस्ट्मेण्ट् कृत्वा लौकिक अनुकूलतां कुर्यात्, तेन अनुष्ठातुं शक्यते। अयं नियमः। अस्तु, समयो जातः अल्लवे? मध्ये अवान्तरविषयाणां चर्चा एव आधिक्येन भवति। अस्मिन् दिने अद्य रिकार्ड् कृतं। सामान्येन अन्यविषयान् रिकार्ड् न करोमि, किन्तु अस्मिन् दिने रिकार्ड् कृतं मया। एतद् अप्लोड् कुर्यां किम्? अप्लोड् ಮಾಡುವುದಾ ಇವತ್ತಿಂದ? अस्तु, ಮಾಡ್ತೀನಿ. ಆಯ್ತು, ಓಕೆ. ಓಂ ಟೈಮ್ ಆಯ್ತಲ್ಲ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ.